श्रीकृष्णाय नमः। श्रीकृष्णकर्णामृतं तृतीयाश्वासः। अस्ति स्वस्त्ययनं समस्तजगतामभ्यस्तलक्ष्मीस्तनं वस्तुध्वस्तरजस्तमोभिरनिशं न्यस्तं पुरस्तादिव। हस्तोदस्तगिरीन्द्रमस्तकतरु प्रस्तारवेस्तारित स्रस्तस्वस्तरुसूनसंस्तरलसत्प्रस्ताविराधास्तुतं। राधाराधितविभ्रमाद्भुतरसं लावण्यरत्नाकरं साधारण्यपदव्यतीतसहजस्मेराननाम्भोरुहम्। आलम्बे हरिनीलगर्वगुरुता सर्वस्वनिर्वापणं वालं वैणविकं विमुग्धमधुरं मूर्धाभिषेक्तं महः। करिणामलभ्य गतिवैभवं भजे करुणावलम्बितकिशोरविग्रहं। यमिनामनारतविहारि मानसे यमुनावनान्तरसिकं परमं महः। अतन्त्रितत्रिजगदपि वृजाङ्गना नियन्त्रितं विपुलविलोचनाज्ञया। निरन्तरं मम हृदये विजृम्भतां समन्ततः सरसतरं परं महः। कन्दर्पप्रतिमल्लकान्तिविभवं कादम्बिनी बान्धवं वृन्दारण्यविलासिनी व्यसनिनं वेषेण भूषामयं। मन्दस्मेरमुखाम्बुजं मधुरिमव्यामृष्टबिम्बाधरं वन्दे कन्दलितार्द्रयौवनवनं कैशोरकं शारङ्गिणः। आमुक्तमानुसममुक्तनिजानुभावम् आरूढयौवनमगूढविदग्धलीलम् आमृष्टयौवनमनष्टकिशोरभावम्। आद्यं महः किमपि माद्यति मानसे मे ते ते भावाः सकलजगति लोभनीयप्रभावाः। नानातृष्णा सुहृदि हृदि मे काममाविर्भवन्तु वीणावेणुक्वणितलसितस्मेरवक्त्रारविन्दान्। नाहं जाने मधुरमपरं नन्दपुण्याम्बुराशेः। सुकृतिभिरादृते सरसवेणुनिनादः रसलहरी विहारनिरवग्रहकर्णपुटे ब्रजवरसुन्दरी मुखसरोरुहसन्मधुपे महसि कदानुमज्जति मदीयमिदं हृदयं। तृष्णातुरे चेतसि जृम्भमाणां मुष्णान्मुहुर्मोहमहान्धकारं पुष्णातु नः पुण्यदयैकसिन्धोः कृष्णस्य कारुण्यकटाक्षकेलिः। निखिलनिगममौलिलालितं पदकमलं परमस्य तेजसः ब्रजभुवि बहुमन्महेतरां सरसकरीशविशेषरूषिताम्। उदारमृदुलस्मितव्यतिकराभिरामाननं मुदा मुहुरुदीर्णया मुनिमनोऽम्बुजाम्रेडितं मदालसविलोचनब्रजवधूमुखास्वादितं कदानुकमलेक्षणं कमपि बालमालोकये। ब्रजजनमदयोऽसिल्लोचनोच्छिष्टशेषी कृतमतिचपलाभ्यां लोचनाभ्यां मुभाभ्यां सुकृदपि परिपातुं ते वयं पारयामः। कुवलयदलनीलं कान्तिपूरं कदानु घोषयोषिदनुगीतयौवनं कोमलस्तनितवेणुनिसस्वनं सारभूतमभिरामसम्पदां धाम तामरसलोचनं भजे। लीलया ललितयावलम्बितं मूलगेहमिवं मूर्तिसम्पदां नीलनीरदविकासविभ्रमं बालमेव वयमाद्रियामहे। वन्दे मुरारिश्चरणारविन्द द्वन्द्वं दयादर्शितशैशवस्य वृन्दारुवृन्दारकवृन्दमौले मन्दारमाला विनिमर्दभीरु। यस्मिन् नृत्यति यस्य शेखरभरैः क्रौञ्चद्विषश्चन्द्रकी यस्मिन् दृप्यति यस्य घोषसुरभिं जिघ्रन् वृषोधूर्जटेः। यस्मिन् सज्जति यस्य विभ्रमगतिं वाञ्छन् हरे सिन्धुरस्तद्वृन्दावनकल्पकद्रुमवनं तं वा किशोरं भजे। अरुणाधरामृतविशेषितस्मितं वरुणालयानुगतवर्णवैभवं तरुणारविन्ददलदीर्घलोचनं करुणालमं कमपि बालमाश्रये। लावण्यवीचिरचिताङ्गभूषां भूषापदारोपितपुण्यवर्हां कारुण्यधारालकटाक्षमालां बालां भजे वल्लभवंशलक्ष्मीं। मधुरैकरसं वपुर्विभोर्मथुरावीथिचरं भजामहे। नगरी मृगशावलोचना नयनेन्दिवरवर्षवर्षितं पर्याकुलेन नयनान्तविजृम्भितेन वक्त्रेण कोमलधरस्मितविभ्रमेण मन्त्रेण मञ्जुलतरेण च जल्पितेन नन्दस्य हन्ततनयो हृदयं धुनोति। कन्दर्पकण्डूलकटाक्षबन्धीरिन्दीवराक्षीरभिलाषमाणान् मन्दस्मिताधारमुखारविन्दान् वन्दामहे वल्लभधूर्तपादान्। लीलाटोपकटाक्षनिर्भरपरेस् वङ्गप्रसङ्गाधिक प्रीते गीतिविभङ्गसङ्गतलसद् वेणुप्रणादामृते। राधालोचनलालितस्य ललितस्मेरे मुरारेर्मुदा माधुर्यैकरसे मुखेन्दुकमले मग्नं मदीयं मनः। शरणागतवज्रपञ्जरे शरणे शार्ङ्गधरस्य वैभवे कृपया धृतगोपविग्रहे कियदन्यन्मृगयामहे वयम्। जगत्त्र्यैककान्तमनोज्ञभूमि चेतस्य जस्रं मम सन्निधत्तां रमासमास्वादितसौकुमार्यं राधास्तनाभोगरसज्ञमोजः। वयमेते विश्वसिमः करुणाकरमूर्ति किं वदन्त्याङ्गे अपि च विभो तव ललिते चपलतरामतिरियं बाल्ये। वत्सपालचरः कोऽपि वत्स श्रीवत्सलाञ्छनः उत्सवाय कदा भावीत्युत्सुके मम लोचने। मधुरिमभरिते मनोभिरामे मृदुलतरस्मितमुद्रिताननेन्दौ त्रिभुवननयनैकलोभनीये महसि वयं व्रजभाजिलालसाः स्मः। मुखारविन्दे मकरन्दबिन्दु निस्यन्दलीलामुरलीनिनादे व्रजाङ्गनापाङ्गतरङ्गभृङ्ग सङ्ग्रामभूमौ तव लालसा स्मः। आताम्रायतलोचनांशुलहरी लीलासुधाप्यायितैः गीताम्रेडितदिव्यकेलिभरितैः स्फीतं व्रजस्त्रीजनैः स्वेदाम्भः कणभूषितेन किमपि स्मेरेण वक्त्रेन्दुना पादाम्भोजमृदुप्रचारसुभगं पश्यामि दृश्यं महः। पाणौ वेणुः प्रकृतिसुकुमाराकृतौ बाल्यलक्ष्मीः पार्श्वे बालाः प्रणयसरसालोकितापाङ्गलीलाः मौलोवर्हं मधुरवदनां भोरुहे मौग्ध्यमुद्रेत् यार्द्राकारं किमपि कितवं ज्योतिरन्वेषयामः। आरूढवेणुतरुणाधरविभ्रमेण माधुर्यशालिवदनाम्बुजमुद्वहन्ति आलोक्यतां किमनया वनदेवतावः कैशोरके वयसि कापि च कान्तियष्टिः। अनन्यसाधारणकान्तिकान्तमाक्रान्तगोपीनयनारविन्दं पुंसः पुराणस्य नवं विलासं पुण्येन पूर्णेन विलोकयिष्ये। साष्टाङ्गपातमभिवन्द्य समस्तभावैः सर्वान् सुरेन्द्रनिकरानिदमेव याचे। मन्दस्मितार्द्रमधुराननचन्द्रबिम्बे नन्दस्य पुण्यनिचये मम भक्तिरस्तु। एषु प्रभाहेषु स एव मन्ये क्षणोऽपि गण्यः पुरुषायुषेषु। आस्वाद्यते यत्र कयापि भक्त्या नीलस्य बालस्य निजं चरित्रं निसर्गसरसाधरं निजदयार्द्रदिव्येक्षणं। मनोज्ञमुखपङ्कजं मधुरसार्द्रमन्दस्मितं रसज्ञहृदयास्पदं रमितवल्लवीलोचनं पुनः पुनरुपास्महे भुवनलोभनीयं महः। स कोऽपि बालः सरसीरुहाक्षः सा च व्रजस्त्रीजनपादधूलिः मुहुस्तदेतद्युगलं मदीये मोमुह्यमानोऽपि मनस्युदेतु। मयि प्रयाणाभिमुखे च वल्लवी स्तनद्वयी दुर्ललितः स बालकः शनैः शनैः श्रावितवेणुनिस्वनो विलासवेषेण पुरः प्रतीयताम्। अतिभूमिमभूमिमेव वा वचसां वासितवल्लवीस्तनं मनसामपरं रसायनं मधुराद्वैतमुपास्महे महः। जननातरेऽपि जगदेकमण्डने कमनीयधाम्नि कमलायते क्षणे व्रजसुन्दरी जनविलोचनामृते चपलानि सन्तु सकलेन्द्रियाणि मे। मुनिश्रेणिवन्द्यं मदभरलसद्वल्लभवधू स्तनश्रोणिबिम्बस्तिमितनयनाम्भोजसुभगं पुनः श्लाघाभूमिं पुलकितगिरां नैगमगिरां घनश्यामं वन्दे किमपि कमनीयाकृतिमहः। अनुचुम्बतामविचलेन चेतसा मनुजाकृतिर्मधुरिमश्रियं विभोः। अयि देव कृष्णदयितेति जल्पताम् अपि नो भवेयुरपि नाम तादृशाः। किशोरवेषेण कृशोदरीदृशां विशेषदृश्येन विशाललोचनं यशोदया लब्धयशो नवाम्बुधेर्निशामये नीलनिशाकरं कदा। प्रकृतिरवतु नो विलासलक्ष्म्याः प्रकृतिजडं प्रणतापराधवीथ्यां सुकृदपि कृतपदं किशोरभावे सुकृतिमनः प्रणिधानपात्रमोजः। अपहसितसुधामदावलेपै रतिसुमनोहरमार्द्रमन्दहासैः व्रजयुवतिविलोचनावलेह्यं रमयतु धाम रमावरोधनं नः। अङ्कुरितस्मेरदशाविशेषैरश्रान्तहर्षामृतवर्षमक्ष्णां सङ्क्रीडतां चेतसि गोपकन्या घनस्तनस्वस्त्ययनं महो नः। मृगमदपङ्कसङ्करविशेषितवन्यमहा गिरितटगण्डगैरिकघनद्रवविद्रुमिताम् अजितभुजान्तरं भजत हे बत गोपवधू स्तनकलशस्थली घूषृणमर्दनकर्दमितम् आमूलपल्लवितलीलमपाङ्गजालैरासिञ्चति भुवनमादृतगोपवेशा बालाकृतिर्मृदुलमुग्धमुखेन्दुबिम्बा माधुर्यसिद्धिरवतान् मधुविद्विषो नः। किरणन्मणिनूपुरं व्रजे चरणाम्भोजमुपास्वसारङ्गिणः सरसे सरसि श्रियाश्रितं कमलं वा कलहंसनादितं शरणं शरणानां शारदाम्भोजनेत्रं निरवधिमधुरिम्ना नीलवेषेण रम्यं स्मरशरपरतन्त्रस्मेरनेत्राम्बुजाभिर्व्रजयुवतिभिरव्याद् ब्रह्मसंवेष्टितं नः। सुव्यक्तकान्तिभरसौरभदिव्यगात्रम् अव्यक्तयौवनपरीतकिशोरभावं गव्यानुपालनविधावनुशिष्टमव्या दव्याजरम्यमखिलेश्वरवैभवं नः। अनुगतममरीणामम्बरालम्बिनीनां नयनमधुरिमा श्रीनर्मनिर्माणसीम्नां व्रजयुवतिविलासव्यापृतापाङ्गमव्यात् त्रिभुवनसुकुमारं देवकैशोरकं नः। आपादमाचूडमतिप्रसक्तैरापीयमानायमिनां मनोभिः गोपीजनज्ञातरसावताद्वो गोपालभूपालकुमारमूर्तिः। दिष्ट्या वृन्दावनमृगदृशां विप्रयोगाकुलानां प्रत्यासन्नं प्रणयचपला पाङ्गवीचितरङ्गैः। लक्ष्मीलीला कुवलयदल श्यामलं धाम कामान्। पुष्णीयान्नः पुलकमुकुला भोगभूषा विशेषम्। जयति गुहुशिखीन्द्रपिञ्छमौलिः सुरगिरिगैरिककल्पिताङ्गरागः सुरयुवतिविकीर्णसूनवर्षस्नपितभूषितकुन्तलः कुमारः। मधुरमन्दशुचिस्मितमञ्जुलं वदनपङ्कजमङ्गजवेल्लितं विजयतां व्रजबालवधूजन स्तनतटीविलुठन्नयनं विभोः। प्रेम से बोलिए भक्त और भगवान की जय हो। जय जय श्री राधे श्याम।